आज निमित्ताने नृसिंह स्तोत्राचा पाठ अवश्य श्री गणेशाय नमः ॐ नमो भगवते तस्मै केशवाय महात्मने यन्नामकीर्तनात् सद्यो नरकाग्निप्रशाम्यति भक्तप्रियाय देवाय परस्मै हरये नमः लोकनाथाय शान्ताय यज्ञशायाधिमूर्तये अनन्ताय प्रमेयाय नरसिंहाय ते नमः नारायणाय गुरवे शङ्खचक्रगदावृते देवप्रियाय महते विक्रमाय नमो नमः वराहाय प्रतर्काय वेदाङ्गाय महीवृते नमो द्युतिमते नित्यं ब्राह्मणाय नमो नमः वामनाय बहुज्ञाय वेदवेदाङ्गधारिणे बलिबन्धनदत्ताय वेदपालाय ते नमः विष्णवे सुरनाथाय व्यापिने परमात्मने चतुर्भुजाय शुद्धाय शुद्धद्रव्याय ते नमः जमदग्नाय रामाय दुष्टक्षत्रान्तकारणे रामाय रावणान्तकाय नमस्तुभ्यं महात्मने अस्मानुत्तरगोविन्दपुतिगन्धि नमोऽस्तु ते